तस्यान् देवाधिसंवसन्त उत्तमेनागयमादयन्ताम् इत्ते देवाय दुर्भागते यमनावास्ये संवसन्तो महित्वा स्वानो यज्ञम् विदुहेश्वराय भवेद्वीरम् निवेशने सङ्गमनेवसोनाम् विश्वारूपाणि वसोऽन्यावेशयन्ति सहस्रबोधगो विभगारणानासानागणवत्यरागम् विधाना अटकेशो प्रथमो वीर्ये नवसोन्मुद्राणादित्यानिहजन्वतम् माध्यगो हिमोर्ममासन्धेषाम् ब्रह्मणा वृद्धो सुगतेन सातावथा स्पर्भ्यगुम् सहवीरागुम् रयन्नियच्छतम् आदित्याश्चाग्निरदश्चाग्नीनादधते दुर्जपूर्णभागो प्रयच्छन्ते सामङ्गिरसान् निरुक्तगो हरिराधे तथादित्या एतो होमावपश्यन्तावजुहवस्ततो वैते दुर्जपूर्णभागो पूर्णमालभन्तदुर्जपूर्णमासा बालभमान एतो होमो पुस्ताज्जुयात् साक्षादेव दुर्जपूर्णमासा बालभते ब्रह्मवादिनो वदन्ति सत्त्वै दुर्जपूर्णमासा भेदयेन योरनुलोमञ्च प्रतिलोमञ्च विद्यादित्यमाभास्याय ऊर्ध्वन्दनुलोमम् पौर्णमास्ते प्रतीतिरन्तप्रतिलोमञ्जत्पौर्णमाजीम् पूर्वामालभेदप्रतिलोमनेनामालभेदामुमरक्षीयमानमन्वरक्षीये तदारस्वतो होमो बृहस्पाज्योयामाभास्यावेदरस्वत्यनुलोममेवैनामालभते पुमाप्यायमानमन्वाप्यायतात्मा वैष्णवरेकादशकपालम् पुरस्तान् निर्वरेत् सरस्वती जलम् वरस्वते यज्ञमुखमेवर्ध्यम् पुरस्तात् वैष्णवो भवति यज्ञो वै विष्णुर्यज्ञमेवारभ्य प्रचलते सरस्वती दुर्भवति सरस्वते द्वादशकपालोमाभास्यावे सरस्वती पूर्णमानः सरस्वान् वादेव साक्षादारभदाध्नोत्याभ्यान् द्वादशकपालस्वरस्वते भवति विघ्नस्ताय प्रजात्ये मिथुनो गावो दक्षिणातमध्ये ऋषयो वा इन्द्रम् प्रत्यक्षन्नावश्यन्दम् वसिष्ठः प्रत्यक्षमपश्यत्सोऽब्रवीत् ब्राह्मणम् ते वक्ष्यामि यथा त्वत्पुरोहिताः प्रजाः प्रजनिष्यन्ते समेतरेभ्यो मा प्रबोधयति तस्मा एतान् सोमभागान् ब्रवीत् ततो वसिष्ठपुरोहिताः प्रजाः प्राजायन्तस्माद्वारिष्ठो ब्रह्मा कार्यः प्रैव जायते रश्मिर्शिक्षया यत्प्राक्षयन्निन्देत्याः देवाईक्षयो देवेभ्येव यज्ञम् प्राहारेव दिवे पादिवन्निन्देत्याः योगेभ्यो यज्ञम् प्राहारशिरम्भोधृष्टे प्रावृष्टिम् निन्देत्याः वृष्टिमेवावरुन्धे प्रवास्यनुवादीत्याः मिथुनत्तायोन्निन्देत्याः अष्टौ वसव एकादश रुद्रा द्वादशादित्या एतावन्तो वै देवान्निन्देत्याः देवानेव पितॄननुसन्तनोति प्रजा निन्देत्याः पितॄनेव प्रजानुसन्तनोति निन्देत्याः प्रजा एव पशूननुसन्तनोति देवतस्योषधेभ्यस्योषधेर्निन्देत्याहुषधेष्वेव पशून्प्रतिष्ठापयति जिन्देत्याः प्राणायत्वा प्राणम् जिन्देत्याः प्रवर्धतेत्याः मिथुनस्ताय सङ्ग्रोहादित्याः प्रजात्येव सुकोशिवेशस्य शिवस्य स्थिरसीत्याः प्रतिष्ठिते अग्निना देवेन मृतनाजयामि गायत्रेण छन्दसा स्तोमेन रसन्तरेण साम्नानषट्कारेण वज्रेण पूर्वजान् भ्रातृयान् पादयाम्यवैनान् पादे प्रत्येनान्वदे स्तिन्भोमि लोकेयोस्मान् स्त्रीन्द्रेन्द्रिष्टोष्टोत्रमेणाख्येनान् ग्रामामीन्द्रेण देवेन मृतनाजयामि त्रैष्ठुरेण छन्दसा पञ्चदशेन स्तोमेन बृहता साम्नावषट्कारेण वज्रेण महजान विश्वेन देवेन प्रतनाजयामि जागतेन छन्दसा सप्तदशेन स्तोमेन नामधेयेन साम्नावषट्कारेण
प्रति इत्येते दस्ते नाहंते दस्ते भूयादय्यते नेवत्तस्ते नाहं वर्तस्ते भूयादय्यते नेहरस्ते नाहं हरस्ते भूयादुम् ये देवायज्ञानायज्ञमः पृथिव्यामध्यासते अग्निं मादेभ्यो रक्षजगत्सेव दुर्गा वयम् आरुणमित्रावरुणावरेण्यारात्रीणां भागो युवयोर्योऽस्ति नादं गृह्णानास्तु मृगस्य लोके तृतीये पृष्ठे अधिरोचने दिवः ये देवायज्ञानो यज्ञमुषोऽन्तरिक्षे ध्यासते वायुर्मादेभ्यो रक्षजगत्सेव दुर्गा वयम् यास्ते रात्रे स्वविदत्ते वयानेरन्तराज्यावाभिरीयन्ति बृहेश्चर्वैः प्रजयान्मग्रे सुवर्हानास्परदायाकुम्भि ये देवायज्ञानो यज्ञमुषो दिव्यध्यासते योर्यो मातेभ्यो रक्षजगत्सेव दुर्गा वयम् येनेन्द्राय समभः परागस्य तवेन हविषा जातवेदः नागश्रेष्याधेत्येनम् यज्ञो वै देवायज्ञमुषन्ति एषु लोकेष्वातत आततामादिमध्यानायोगिता धियो तस्य ये देवायज्ञानो पृथिव्यामध्यासते ये अन्तरिक्षे ये दिवीत्या हेमादेव लोकादस्त्रेत्वामेत्य भवेशो मेने ध्यानाद्येवतास्त्रेज्यश्चक्रावञ्जाग्नेयम् पञ्चकपालमुदवसाने जन्मर्वरे लक्ष्यः सर्वा देवता पुष्पाङ्को यज्ञो देवतास्त्रेव यज्ञम् जावदभ्येव अत्यर्गायत्र छन्दास्तैरभ्यर्थयति यत् पंचकपालं करो दष्टाकपालः कार्यो स्वाक्षरागायत्रीयत्रोत्तिर्गायत्रुषन्दास्ते नैवेदं छन्दसामर्थयति पञ्चौजाज्यानुवाक्ये भवतः पाङ्गो यज्ञस्तो नैव यज्ञान्नैति सूर्यो मा देवो देवेभ्यः पातु भागिरन्तरिक्षाद्निरमानोऽग्निर्मा पातु चक्षुषः तक्षसोधरविधर्मिष्टनिर्षण एतेभिस्त्वमनामभिर्विदेमते अहं वरस्तादः भवस्तादहं ज्योतिषावितमो भवार यदन्तरिक्षन्नुलुमे विदाभूतः गूर्जमुभयतो दिवर्षाहं भूयातमुत्तमस्तमानानामासमुद्रादान्वरिक्षामरुतो वर्षयन्तोन्नं भयपृथिवीं रुद्रो दिव्यस्य देहीशानोऽभिधातुम् भजभोवा एते यदादित्य एष रुद्राय रग्निरोषधेः प्रास्यात्नामादित्यं जोति रुद्रादेव पशोऽनन्तर्दधात्यथो ओषधेष्वेव पशोन् प्रतिष्ठापयति यज्ञस्य वितरोति पन्थान्नागस्य पृष्ठे अधिरोचने दिवः येन हव्यं महसि यासि दूत इतः प्रचेता अमृतस्वरीयान् यास्ते विश्वासमिधस्वञ्जज्ञेयाः पृथिव्यां बहिर्लोक्येयाः तास्ते छन्द्वाहुलिङ्गुलस्य देवाय देयमानाय शर्मा आकाशानस्तुतीर्यगोराय स्वस्पष्टियम् बृहस्पतिना राजा स्वराजोपष्टियजमानाय तिष्ठा संसारण्याभिपरिधा हृदय संसारण्यां व्यवोषधीभिः संवारज्ञानप्रजयामज्जलादी क्षिरासनभोराजभस्मे त्रैदो ब्रह्मणस्पद्देवे वर्णेन सीदतो अथाहमनुभामिने स्वे लोके विशा इह सुप्रजहस्त्वावयो ध्रुवद्देरुपसेदिमा अग्ने नवत्मलम्भनमनोद्घातो अदाध्यम् इमं विश्यामि करुणस्य पाठय्यमवध्रेत सविता सुकेतः धातुश्चयोनो सुकृतस्य लोके स्योनं मे धावत्यारोमि प्रेक्ष्यवेक्ष्यवस्य भावेरन्मत्तिष्ठे क्रन्वयत्परिधर्मध्यं ददता रुद्रावदृष्टादि युवानाममामायिकुलेभ्यो विश्वेभ्यो भूदेभ्यः पन्नेजनेर्गृह्णामि यज्ञाय वः पन्नेजने साधयामि विश्वावतो वृष्टियावतः वादेवावीरनुसन्धृतिश्वारे रागुंसिधिरीजागन् देवानि यज्ञानि देवेभ्यो यज्ञमधिषन्नस्मिन् स्वाहाकृताः समुद्रेष्ठाकम् धर्ममादिष्ठतानो पारस्य वत्पन्निरयिदिताः
स्रवा भवति छन्दसामेव सेनावत्यति तृतीयस्याभितो दिवि सोमासेत्पङ्गायत्र्याः तस्य वर्णमच्छेद्य तत्पर्णो तत्पर्णस्य वर्णत्वयस्य वर्णमयीभवति आहुतिर्देवस्य देवाहुतिर्देवा वै ब्रह्मन् वदन्त तत्पर्णौ वायुनाश्रवा वै नामयस्य वर्णमयीभवति ब्रह्म वै वर्णाविन्भरदान्नं विण्णारुते स्वत्वस्य वर्णमयीभवत्याश्वत्य ब्रह्मैरस्यद्योतिराष्ट्रं वै भरद्राष्ट्रमेवश्यद्योहति प्रजापतिर्वाजोत्सायत्राहति प्रत्यतिष्ठत्ततो विगङ्गधौततिष्ठत्ततः प्रजाश्रियतैश्च वैगङ्गते ध्रुवा भवति प्रत्येवास्याहुरयस्तिष्ठन्त्यथो प्रैवजायत एकं वै सृजागो रोमन्यस्यैव गौरवाश्रिता भवन्ति सर्वाण्येवैरगो रोमाणि रोमापतिष्ठन्ते नास्यापरोपमात्मञ्जायते उपरामगृहेवादि प्रजापतये ज्योतिष्पदे ज्योतिष्पन्दं गृह्णामि दक्षाय दक्षवृधे रागं देवेभ्योऽप्तिरिक्तेभ्यस्तत्तायुभ्य इन्द्रज्येष्ठेभ्यो वरुणराजभ्यो वाताभिभ्यः पर्जन्यात्मभ्यो दिवे प्रान्तरिक्षायुक्ताभ्युज्येत्वापेत्रस्तिलो मनोभजिज्यासतो दक्षमयो नो राजीयति वन्यः प्राणायत्वा प्राणायत्वा ज्ञानायत्वा सतेत्वा स्वाभ्यस्पोदरीभ्यो देवेभ्यो यतः प्रजाक्षित्राजा इन्द्रस्ते प्रजापतये विभूतामुन्ने ज्योतिष्मदे ज्योतिष्मन्दं जोमि ैरमानश्च देवतामन्तरितस्तस्या आवृश्चेते प्राजापत्यन्तरिग्रहं प्रजापतिः सर्वा देवता देवताभ्य एव लिम्भवादे रूपय्यदेहद्रहो यस्यैजदृष्ट्यते सर्वाण्येवैनगो रोमाणिपदोनामुपतिष्ठन्तौ प्रजापगृहीवादि प्रजापतये ज्योतिष्पदे ज्योतिष्पन्दं गृह्णामि ज्योतिरेवाणिपुंसमानान्तरोक्तिर्केभ्यस्तत्तायुभ्यैत्याह तावदेर्वै देवतास्ताभ्येवैनोदम्पाद्येन्द्रद्रियसोमनैत्याह प्रादुर्यापनोदय प्राणायुक्ता प्राणायुक्तेत्याह प्राणानेव यजमाने तस्मै प्रजापतये विभूतावन्ने ज्योतिष्पदे ज्योतिष्पन्दं जोमीत्याह प्रजापतिः सर्वा देवता सर्वाभ्येवैनं देवताभ्यो ज्योत्याज्य ग्रहं गृह्णीयात्ते रामस्तमे दोमा आज्यं वेदस्ते भवति सोमगृहं गृह्णीयात् रामस्य ब्रह्मवत्यं वै होमो ब्रह्मवत्यस्ते भवति ग्रहं गृह्णीयात् पशुवास्योर्वैदभ्योर्पशव ऊर्तेनास्माऊर्जं पशो न वरुन्धे प्रेत्रकमतिरुञ्जन्ति विश्वेद्यर्यदेतेर्भवन्त्यो साधो स्वादीयस्वादुनासुविलासमत ऊषोधुपधुनाहयोधि उभयावृहेवादि प्रजापतये त्वादुष्टं गृह्णान्येतलेयोनि प्रजापतये प्राणग्रहान् गृह्णात्येतावत्त्वास्ति यावदेते ग्रहास्त्वमाच्छन्दानोऽपि पृष्ठानि देवास्ति गतवरुन्धे ज्येष्ठा वा एवान् ब्राह्मणा पुरा जावत्वन्तस्मात् तेषां गुणगर्भादिशोऽभिजिताभो वनयस्केते दृश्यन्ते द्वैश्चरेव रक्षत्यभिदिशो ते पञ्चदृश्यन्ते पञ्चदशसवत्वास्तेव दिग्भ्रमन्ति नवनदृश्यन्ते न भवै मनुषे प्राणाः प्राणादेव इदमाने हृदयसलिप्रायणीये दोदयनीये चुष्यन्ते प्राणा वै प्राणग्रहा प्राणेरेव प्रयन्ति प्राणे नृत्यन्ते च सदेहं नृत्यन्ते प्राणा वै प्राणग्रहा प्राणेभ्यः एतत् प्रजायन्ति वामदेव्ययोनेश्चवदेन समेहं वामदेव्ययोनेश्चवदेयत्र समेहं नृत्यन्ते प्राणेभ्य एव तत् प्रजायन्ति देवं देव्याधिया भरता जातवेदसं हव्यानो वक्षदा वृषभ अयमस्य प्रदे भजरोहता यज्ञाययेते रथोनयो अभिवृतो गणेवाञ्चेत दिक्मना अयमद्यरुदस्य जवृतादिभजन्मनः
सहरसित्सहीयान् देवो जीवातवे कृतः इडायास्त्वापदे वयन्नाभा पृथिव्याधि जातवेदो निधे मह्यज्ञे हव्याय बोधवे कुलायनं घृतवन्तमोघमित्रे यज्ञन्वयजमानाय साधु शीलहोतस्थौ लोकेषु विद्वान् आदयायितगुरुगुलस्य योनौ देवावीर्देवान् अभिषायिदास्तज्ञे बृहद्दिनमानेव योधाः देवताहो दृढवदेविदानस्तेजोदी दिवागोमसुलक्षः अलब्धम् वृतत्वनिर्वसिष्ठः सहस्रम् भरस्सिति विक्वास्ति त्वन्लोकसवनः परस्पात्त्वमस्य आवृणवप्रणेता अग्ने भोगस्य नस्तने धनो नाम प्रयच्छन्तीत्यद्योधिगोपाः अभिपादेव सवितरीयाणाम् भार्याणाम् सदा बन्धागिनीमहे इमं यज्ञं विविक्षुताश्वस्य भागतः तमुत्पादध्यं पुत्रैः अथर्वणः पुत्रहरं पुरन्दरम् तमुत्पापाक्षोर्धातमेधेदस्यन्तमम् धनञ्जयोर्णे उपब्रुवन्दन्तभवदत्यवृत्तहाजनि धनञ्जयोर्णे आयगोहस्तेन काजिनगोमिषञ्जागन्न बिभ्रति विषाभक्त्यग्रस्तद्धरम् प्रदेवं देववेदये भरतावसवित्तमम् आस्येयो नोदिशीततो आजातं जातवेदसि प्रियकोशुसीतातिथिम् स्योना बृहपतिम् अग्निनाग्निस्वनिभ्यते कविर्बृहपतिर्युवा अव्यवाद्युक्त्वास्य त्वत्पुष्यज्ञे अर्जुना विप्रोवित्तेरसान् सदा लक्ष्यादविभ्यते इम्मनन्त सुकृतम् पुरो यावानमादिषु सेषक्षयेर्वाक्यम् यज्ञेन यज्ञमयन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनागम् महिमानस्य जन्ते यत्र पूर्वे साभ्याः सन्ति